नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं
एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणम् एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम्
नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं
एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एषो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं
नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुणं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं
नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्ताणं
नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौव साहुनं एसो पञ्चनमोकारो सौव पावपणासनो मङ्गलानं च सौवेसिं पढमं हवै मङ्गलम्
नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलं नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वझायाणं नमो लोये सौवसाहुणं एसो पञ्चनमोकारो सौवपावपणासनो मङ्गलानं च सौवेसिन् पढमं हवै मङ्गलम्।